दशमस्कन्धः अथैकपञ्चाशत्तमोऽध्यायः 51st chapter। श्रीशुक उवाच तं विलोक्य विनिष्क्रान्तम् उज्जिहानमिवोडुपं दर्शनीयतमं श्यामं पीतकौशेयवाससं श्रीवत्सवक्षसम्भ्राजत् कौस्तुभामुक्तकन्धरं पृथुदीर्घचतुर्बाहुं नवकञ्जारुणेक्षणं नित्यप्रमुदितं श्रीमत् सुकपोलं शुचिस्मितं मुखारविन्दं बिभ्राणं स्फुरन्मकरकुण्डलं वासुदेवो ह्ययमिति पुमान् श्रीवत्सलाञ्छनः चतुर्भुजः अरविन्दाक्षः वनमाली अतिसुन्दरः लक्षणे नारदः प्रोक्तैः नान्यो भवितुमर्हति निरायुधः चलन् पद्भ्यां योत्स्येनेन निरायुधः इति निश्चित्य यवनः प्राद्रवन्तं पराङ्मुखम् अन्वदावज्जिघृक्षुस्तं दुरापमपि योगिनां हस्तः प्राप्तमिवात्मानं हरिणा सपदे पदे नीतो दर्शयता दूरं यवनेशो अद्रिकन्दरं पलायनं यदुकुले जातस्य तव नोचितम् इति क्षिपन् अनुगतो नैनं प्राप हताशुभः एवं क्षिप्तोऽपि भगवान् प्राविशद्गिरिकन्दरं सोऽपि प्रविष्टः तत्रान्यं शयानं ददृशे नरं नन्वसौ दूरमानीय शेते मामिह साधुवत् इति मत्वाच्युतं मूढः तं पदा समताडयत् स उत्थाय चिरं सुप्तः शनैः उन्मील्य लोचने दिशो विलोकयन् पार्श्वे तमद्राक्षीदवस्थितं स तावत् तस्य रुष्टस्य दृष्टिपातेन भारत देहजेनाग्निना दग्धो भस्मसादभवत्क्षणात् राजोवाच को नाम स पुमान् ब्रह्मण् कस्य किं वीर्य एव च कस्मात् गुहां गतः शिष्ये किं तेजो यवनार्दनः श्रीशुक उवाच स इक्ष्वाकुकुले जातो मान्धातृतनयो महान् मुचुकुन्द इति ख्यातः ब्रह्मण्यः सत्यसङ्गरः स याचितः सुरगणैः इन्द्राद्यैः आत्मरक्षणे असुरेभ्यः परित्रस्तैः तद्रक्षां सोकरोचिरं लब्ध्वा गुहं ते स्वपालं मुचुकुन्दमता ब्रुवन् राजन् विरमतां कृच्छ्रात् भवानः परिपालनात् नरलोके परित्यज्य राज्यं निहतकण्टकम् अस्मान् पालयतो वीर कामास्ते सर्व उज्झिताः सुता महिष्यो भवतो ज्ञातयो मात्यमन्त्रिणः प्रजाश्च तुल्यकालीया नाधुना सन्ति कालिताः कालो बलीयान् बलिनां भगवान् ईश्वरो व्ययः प्रजा कालयते क्रीडन् पशुपालो यथा पशून् परं वृणीष्व भद्रं ते ऋते कैवल्यमद्यनः एक एवेश्वरस्तस्य भगवान् विष्णुः अव्ययः एवमुक्तः स वै देवान् अभिवन्द्य महायशाः अशयिष्टगुहाविष्टो निद्रया देवदत्तया स्वापं यातं यस्तु मध्ये बोधये त्वामचेतनः सत्वया दृष्टमात्रस्तु भस्मीभवतु तत्क्षणात् यवने भस्मसान्नीते भगवान् सात्वतर्षभः आत्मानं दर्शयामास
मुचुकुन्दाय धीमते तमालोक्य घनश्यामं पीतकौशेयवाससं श्रीवत्सवक्षसम्भ्राजत कौस्तुभेन विराजितं चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुः प्रसन्नवदनं स्फुरन्मकरकुण्डलं प्रेक्षणीयं नृलोकस्य स अनुरागस्मिते क्षणम् अपीच्य वयसम्मत्त मृगेन्द्रोदारविक्रमं पर्यपृच्छन् महाबुद्धिः तेजसा तस्य दर्शितः शङ्कितः शनकैराजा दुर्दर्शमिव तेजसा मुचुकुन्द उवाच को भवानिह सम्प्राप्तो विपिने गिरिगह्वरे पद्भ्यां पद्मपलाशाभ्यां विचरस्युरुकण्टके किं स्वित्तेजस्विनां तेजः भगवान् वा विभावसुः सूर्यः सोमो महेन्द्रो वा लोकपालो अपरोऽपि वा मन्ये त्वां देवदेवानां त्रयाणां पुरुषर्षभं यद्बाधसे गुहाद्वान्तं प्रदीपः प्रभया यथा शुश्रूषतामव्यलीकम् अस्माकं नरपुङ्गव स्वजन्मकर्मगोत्रं वा कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्र ऐक्ष्वाकाक्षत्रबन्धवः मुचुकुन्द इति प्रोक्तः यौवनाश्वात्मजः प्रभो चिरः प्रजागरश्रान्तो निद्रयोपहतेन्द्रियः शयेऽस्मिन् विजने कामं केनापि उत्थापितोऽधुना सोऽपि भस्मीकृतो नूनम् आत्मीयेनैव पाप्मना अनन्तरं भवान् श्रीमान् लक्षितो अमित्रशातनः तेजसा ते अविषह्येन भूरि द्रष्टुं न शक्नुमः हतौजसो महाभाग माननीयोऽसि देहिना एवं सम्भाषितो राज्ञा भगवान् भूतभावनः प्रत्याह प्रहसन्वान्या मेघनादगभीरया श्रीभगवानुवाच जन्मकर्माभिधानानि सन्ति मेऽङ्गसहस्रशः न शक्यन्ते अनुसङ्ख्यातुम् अनन्तत्वात् मयापि क्वचिद्रजांसि विममे पार्थिवान्युरुजन्मभिः गुणकर्माभिधानानि न मे जन्मानि कर्हिचित् कालत्रयोपपन्नानि जन्मकर्माणि मे नृप अनुक्रमन्तो नैवान्तं गच्छन्ति परमर्षयः तथापि अद्यतनान्यङ्ग शृणुष्व गततो मम विज्ञापितो विरिञ्चेन पुराहं धर्मगुप्तये भूमेर्भारायमानानाम् असुराणां क्षयाय च अवतीर्णो यदुकुले गृह आनकदुन्दुभेः वदन्ति वासुदेव इति वसुदेवसुतं हिमा कालनेमिर्हतः कंसः प्रलम्बाद्याश्च सद्विषः अयं च यवनो दग्धो राजन्ते तिग्मचक्षुषा सोऽहं तवानुग्रहार्थं गुहामेतामुपागतः प्रार्थितः प्रचुरं पूर्वं त्वयाहं भक्तवत्सलः वरान् वृणीष्व राजर्षे सर्वान् कामान् ददामि ते मां प्रपन्नो जनः काश्चित् न भूयो अर्हति शोचितुं श्रीशुक उवाच इत्युक्तस्तं प्रणम्याः मुचुकुन्दो मुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरन् मुचुकुन्द उवाच विमोहितोऽयं जन ईश मायया त्वदीयया त्वां न भजत्यनर्थदृक् सुखाय दुःखप्रभवेषु सज्जते
गृहेषु योषित्पुरुषश्च वञ्चितः लब्ध्वा जनो दुर्लभमत्र मानुषं कथञ्चिदव्यङ्गमयत्नतो नघ पादारविन्दं न भवत्यसन्मतिः गृहान्धकूपे पतितो यथा पशुः ममेष कालोजितनिष्फलो गतो राजश्रियोन्नद्धमदस्य भूपतेः मर्त्यात्मबुद्धे सुतदारकोशभूषु आसज्जमानस्य दुरन्तचिन्तया कलेवरेऽस्मिन् खटकुड्यसन्निभे निरूढमानो नरदेव इत्यहं मृतो रते भाष्पपदात्यनीकपैः का पर्यटन्त्वा गणयन् सुदुर्मदः प्रमत्तमुच्चैः इति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रमत्तः सहसा विपद्यसे क्षुल्लेलिहानो हिरिवाखुमन्तकः पुरारतैर्हेम परिष्कृतैश्चरन् मतङ्गजैर्वा नरदेव संकितः स एव कालेन दुरत्ययेन ते कलेवरो विक्रिमिभस्मसंकितः निर्जित्य दिक्चक्रमभूतविग्रहो वरासनस्तः समराजवन्दितः गृहेषु मैथुन्यसुखेषु योषिता क्रीडामृगः पूरुष ईशनीयते करोति कर्णानि तपस्सु निष्ठितो निवृत्तभोगस्तदपेक्षया ददत् पुनश्च भूयेयमहं स्वराडिते प्रवृद्धतर्षो न सुखाय कल्पते भवापवर्गो भ्रमतो यदा भवेज्जनस्य तर्ह्यच्युतसत्समागमः सत्सङ्गमो यर्हि तदैव सङ्गतौ परावरेशे त्वयि जायते मतिः मन्ये ममानुग्रह ईशते कृतो राज्यानुबन्धापगमो यदृच्छया यः प्रार्थ्यते साधुभिरेकचर्यया वनं विविक्षद्भिः अखण्डभूमिपैः न कामयेन्यं तव पादसेवनाद् अकिञ्चनः प्रार्थ्यतमात् परं विभो आराध्य कस्त्वां ह्यपवर्गदं हरे वृणीत आर्यो वरमात्मबन्धनं तस्माद्विसृज्याशिष ईश सर्वतो रजस्तमः सत्त्वगुणानुबन्धनाः निरञ्जनं निर्गुणमद्वयं परं त्वान्यप्तिमात्रं पुरुषं व्रजाम्यहं चिरमिह वृजिनार्तस्तप्यमानोऽनुतापैः अवितृषषडमित्रो लब्धशान्तिः कथञ्चित् शरणदसमुपेतस्त्वत्पदाब्जं परात्मन् अभयमृतमशोकं पाहि मापन्नमीश श्रीभगवानुवाच सार्वभौममहाराज मतिस्ते विमलोर्जिता वरैः प्रलोभितस्यापि न कामैर्विहता यतः प्रलोभितो वरैर्यत्वम् अप्रमादाय विद्धि तत् न धीर्मयि एकभक्तानाम् आशिल्भिः भिद्यते क्वचित् युञ्जानानाम भक्तानां प्राणायामादिभिर्मनः अक्षीणवासनं राजन् दृश्यते पुनरुत्थितं विचरस्व महीं कामं मय्यावेशितमानसः अस्त्वेव नित्यदा तुभ्यं भक्तिः मय्यनपायिनी क्षात्रधर्मस्थितो जन्तून् यवधीर्मृगयादिभिः समाहितस्तत्तपसा जह्यगं मधुपाश्रितः जन्मन्यनन्तरे राजन् सर्वभूतसुहृत्तमः भूत्वा द्विजवरस्त्वं वै मामुपैष्यसि केवलम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे मुचुकुन्दस्तुतिर्नाम एकपञ्चाशत्तमोऽध्यायः। श्री हरये नमः।
श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।